शान्तिरेधि धृते त्रिगो हवामित्रश्चमा चक्षुरा सर्वाणि भूतानि समे स्वन्तामो मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षय मित्रश्च चक्षुषा समीक्षामहे धृते त्रिगो हवा ज्योते सन्दृशि जिज्ञासा ज्योते सन्दृशि जिज्ञासम् नमस्ते हर्षे शोचिके नमस्ते अस्वस्तिके अन्नस्ते अस्मत्तपन्तो हेतयः पावको अस्मभ्यगो शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयितारे नमस्ते भगवन् अस्तु यतः स्वः समीहसे ततो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुमित्रियाणः आपहो गणयः सन्तु दुर्मित्रियः तस्मै सन्तु जोष्म वेष्टियं च वयं दिक्मः तचक्षुर्देवहितं पुरुषा शुक्लमुच्चरतापस्येम शरदः शतं जीवेम शरदः शतको शृणुयाम शरदः शतं प्रभवाम शरदः शतमदीनाः श्याम शरदः शतं भूयस शरदः शतातो हरिः ओम स्वस्तिनः इन्द्रो बृहस्पतिः स्वस्तिनः पूर्वा विश्ववेदा स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पयः गदिघो पयो दिव्यन्तरिक्षे पयो धाः पयस्वतीः प्रतिशः सन्तु मशम्भ विष्णोरणान्नमसि विष्णोः विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णुवेत नयन्ते त्वदापातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दिव्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति